ईपीजी पाठशाला मध्ये अत्र भवतां भवतीनां च स्वागतम्। मम नाम कौशलेन्द्र पाण्डेयः, अहमस्मि साहित्य विभागाध्यक्षः काशी हिंदू विश्वविद्यालये। अद्यतावत् अस्यां कक्षायां अप्रस्तुत प्रशंसा अतिशयोक्ति प्रतिवस्तुपमा दृष्टांत दीपक दीपकं तुल्य योगिता प्रभृतीनाम अलंकाराणां अत्र विवेचनं मया क्रियते। मया पूर्वमपि उक्तं यत् एतेषां अलंकाराणां विकासः शनैः शनैः संजातः। भरतमुनिना नाट्यशास्त्रे केषाञ्चिदेव अलंकाराणां निरूपणं कृतं। तत्र लक्षणम् इति नामनापि भरतमुनिना कस्यापि नाट्यतत्त्वविशेषस्य निरूपणं कृतं वर्तते। शनैः शनैः तेषामेव लक्षणानाम् अलङ्काररूपेण अलङ्कारशास्त्रे विकासः सञ्जातः। वस्तुतः अलङ्कारः काव्ये चारुत्वम् आतनोति। यतो हि यदि चारुता नास्ति तर्हि सहृदयानाम् अन्येषामपि आकर्षणम् एव नैव भविष्यति। अथ च किं तत्र उक्तिवैचित्र्यम् इत्यपि न भविष्यति। अतः केनचित् आचार्येण राजशेखरेण मन्ये उक्तिविशेषः काव्यम् इति कथितम्। तर्हि काव्यत्वं यदि भवति तत्र अलङ्कारता अपि भवति। अलङ्कारेणैव तत्र चारुता अस्माभिः अनुभूयते। तर्हि इदानीम् अप्रस्तुतप्रशंसा इत्यादि अलङ्काराणां निरूपणं काव्यप्रकाशानुसारेण अस्माभिः क्रियते। आयन्ति तत्र लक्षणं वर्तते अप्रस्तुतप्रशंसायाः। अप्रस्तुतप्रशंसाया सैव प्रस्तुताश्रया, अप्राकरणिकस्याभिधानेन प्राकरणिकस्याक्षेपः अप्रस्तुतप्रशंसा इति वृत्तौ वर्तते। अत्रायमर्थः यत्र प्रस्तुतस्य अर्थस्य प्रतीत्यर्थम् अप्रस्तुतस्य वर्णनं क्रियते तत्र अप्रस्तुतप्रशंसानामकः अलङ्कारः। अत्र आशङ्क्यते समासोक्तावपि एवमेव भवति, तर्हि एवं न। यतोहि समासोक्तौ तु प्रस्तुतमुखेन अप्रस्तुतार्थः व्यज्यते, अतः अनयोर्भेदः। एवं प्रकारेण अस्य अप्रस्तुतप्रशंसा इत्याख्यस्य अलङ्कारस्य पञ्चभेदाः निरूपिताः सन्ति। यदुक्तं ग्रन्थकारेण कार्ये निमित्ते सामान्ये विशेषे प्रस्तुते सति तदन्यस्य वचस्तुल्ये तुल्यस्येति च पञ्चधा। अर्थात् कार्ये प्रस्तुते वर्णनीयत्वेन प्रकृते सति तदन्यस्य अप्रस्तुतस्य कारणस्य वचो वर्णनं प्रथमो भेदः। निमित्ते कारणे प्रस्तुते सति तदन्यस्य अप्रस्तुतस्य कार्यस्य वच इति द्वितीयो भेदः। सामान्ये प्रस्तुते सति तदन्यस्य अप्रस्तुतस्य विशेषवच इति तृतीयो भेदः। विशेषे प्रस्तुते सति तदन्यस्य अप्रस्तुतस्य सामान्यस्य वच इति चतुर्थो भेदः। पञ्चमश्च भेदः वर्तते तुल्ये प्रस्तुते सति तदन्यस्य अप्रस्तुतस्य तुल्यस्य वच इति। इदानीं भेदाः उदाह्रियन्ते। कार्ये प्रस्तुते कारणस्य वर्णनं यथा। उदाहरणं वर्तते याताः किन्न मिलन्ति सुन्दरी पुनश्चिन्ता त्वया मत्कृते नो कार्या नितरां कृशासि कथयत्येवं सबास्पे मयि लज्जा मन्थरतारकेण निपतत्पीताश्रुणा चक्षुषा दृष्ट्वा मां हसितेन
भावि मरणोत्साहस्तया सूचितः। अत्र प्रस्थानात् किमिति निवृत्तोसि इति कार्य पृष्ठे कारणम् अभिहितम्। कारणं प्रियाभावि मरणोत्साह रूपं तस्यैवाभिधानम् अत्र इति अप्रस्तुत प्रशंसा। अत्र छन्दः वर्तते शार्दूल विक्रीडितम्। कारणे प्रस्तुते सति कार्यस्य वर्णनं यथोदाहरति। राजन राजसुता न पाठयति मां देव्यापि तूष्णीं स्थिता, कुब्जे भोजे मां कुमार सचिवेर्नाद्यापि किं भुज्यते। इत्थं नाथ शुकस्तवारि भवने मुक्तोद्ध्वगैः पञ्जरात् चित्रस्थान अवलोक्य शून्यवलभिवेकैकमाभाषते। अत्र प्रस्थानोद्यतं भवन्तं ज्ञात्वा सहसैव यदरयः पलाय्य गता इति कारणे प्रस्तुते कार्यम् उक्तम्। केनापि कविना कोऽपि राजा वर्ण्यते स्तूयते वा? तदत्रायम् अभिप्रायः यत् हे राजन्, केवलं ते सोपरि आक्रमणसूचनां प्राप्य तव शत्रवः स्वराजभवनं विहाय त्वरया पलायन्ते। अस्मिन् पलायनक्रमे पञ्जरस्थः शुकः केनापि न नीतः। तथा भूतं तं दृष्ट्वा केनापि पान्थेन सह शुकः पिञ्जरोद्घाटनात् मुक्तः सञ्जातः। किन्तु इदानीं सः शून्यराजभवने भित्तिगतचित्रस्थान् सर्वान् विलोक्य तथा व्यवहरति इति। अत्र पथिकमुक्तशुकभाषणं कार्यम् उक्तं वर्तते, किन्तु शत्रुपलायनरूपं कारणं नोक्तं। कार्येनैव कारणं व्यज्यते इति इदं तात्पर्यम्। सामान्यप्रस्तुते विशेषणस्य वर्णनं यथा। एतत् तस्य मुखात् कियत् कमलिनी पत्रे कणं वारिणो यन्मुक्तामणिरित्यमस्तसजडः सृणवन् यदस्मादपि अङ्गुल्यग्रलघुक्रिया प्रविलयन् न्यादीयमाने शनैः कुत्रोड्डीयगतो ममेत्यनुदिनं निद्रातिनान्तः शुचः। अत्र पद्ये कस्यचिन् मूर्खस्य वर्णनं कृतं। कमलिनीपत्रस्थं जलकणं मौक्तिकं सः मूर्खः ज्ञातवान्। अस्मादपि अधिकं यत् तस्य मौर्ख्यं यत् तज्जलकणं मौक्तिकबुद्ध्या ग्रहीतुं शनैरपि तस्याङ्गुल्यग्रयोः स्पर्शक्रियैव अङ्गुलावेव तज्जलकणं लीयमानं जातं। तर्हि मत् मौक्तिकं कुत्र उड्डीय गताम् इति सः सर्वथा चिन्तितः नैव स्वपिति इति। तत्र ग्रन्थकारेण वृत्तौ अत्रास्थाने जडानां ममत्वसम्भावना भवति इति सामान्ये प्रस्तुते विशेषः कथितः इति। अस्यायम् आशयः यत् मूर्खानाम् अयोग्यस्थाने एव आत्मीयत्वं भवति इति सामान्ये प्रस्तुते जडविशेषस्य वारिकणे मुक्ताबुद्धित्वरूप अप्रस्तुतत्वं विशेषस्य कथनम् अप्रस्तुतप्रशंसा। चतुर्थो भेदः, विशेषे प्रस्तुते सामान्यस्याभिधानम् उदाह्रियते। यथा सुहृद वधुवाष्पजल प्रमार्जनं करोति वैरप्रतियातनेन यः, स एव पूज्यः सपुमान् सनीतिमान् सुजीवितं तस्य स भाजनं श्रियः। वृत्तौ वर्तते, अत्र कृष्णं निहत्य नरकासुरवधूनां यदि दुःखं प्रशमयसि तत् त्वमेव श्लाघ्य इति विशेषे प्रकृते सामान्यम् अभिहितं। स्पष्टमेव अत्र वर्तते, अत्र श्रीकृष्णेन हते नरकासुरे तस्य नरकासुरस्य सुहृदं प्रति मन्त्रिण उक्तिः पद्येऽस्मिन् वंशस्थवृत्तं वर्तते। तुल्ये प्रस्तुते तुल्याभिधानम्। अप्रस्तुतप्रशंसायाः पञ्चमस्य भेदस्य त्रयः प्रकाराः सम्भवन्ति। श्लेषहेतुका प्रस्तुतप्रशंसा, समासोक्तिहेतुका प्रस्तुतप्रशंसा, सादृश्यमात्रहेतुका प्रस्तुतप्रशंसा इति। यथोक्तं वृत्तौ ग्रन्थे तुल्ये प्रस्तुते तुल्याभिधाने त्रयः प्रकाराः, श्लेषः समासोक्तिः सादृश्यमात्रं वा तुल्यातुल्यस्य हि आक्षेपे हेतुः क्रमेणोदाह्रियते। मुंस्त्वादपि प्रविचलेद्यदि यद्यधोऽपि यायाद्यदि प्रणयनेन महानपि स्यात् अभ्युद्धरेत्तदपि विश्वमिति दृशीयं केनापि दिक् प्रकटिता पुरुषोत्तमेन। भल्लटशतकस्य पद्यस्यायमभिप्रायः, केनापि मन्त्रिणा कश्चित् राजा प्रतिबोध्यते यत् लोकहिताय यत्किञ्चिदपि क्रियते तत्सर्वं समीचीनमेव भवति। यथा भगवता पुरुषोत्तमेनापि एतादृशी कार्यपरम्परा प्रतिपादिता, तत्र विश्वरक्षणाय यदि पुरुषत्वादपि प्रचलेत् मोहिनीरूपधृतेन
विश्वना विश्वक्षणाय दैत्येभ्यः सुधा कलशोपहृतः इति अस्माभिः ज्ञायते। अथ च अधोपि आयात् तत्र पृथ्वी रक्षणाय वराह रूपेण धृतेन विष्णुना पातालगमनं कृतम् इत्यपि अस्माभिः ज्ञायते। एवमेव प्रणयने अर्थात याचने महत्वरहितोपि स्यात् बलेः प्रार्थनावसरे वामनत्वम् अङ्गीकृतम् इति सर्वं कृतं भगवता विश्वसंरक्षणाय इति तु श्लेषेण भगवत्पक्षे अर्थः तथैव राजपक्षेपि अर्थः तद्यथा शौर्यादेरपि यदि प्रविचलेत् अधः सम्पद्भ्रंशमपि यदि यायात् तथा याचनाकर्मणि महत्त्वहीनोऽपि स्यात् तदा शत्रुप्रभृतिभिः अपहृतं स्वकीयं राज्यं प्राज्यञ्च किं वा सम्पूर्णमेव जगत् उद्धरेत् इति केनापि सत्पुरुषेण इति परम्परा प्रकटिता। भवतापि राजन् तथा भूत्वा स्वराज्योद्धारः कर्तव्य इति भावः। अत्र वर्णनीयतया सत्पुरुषे प्रस्तुते तत्तुल्यस्य विष्णोरभिधानम्। तत्र पुंस्त्वादिविशेषणानां पुरुषोत्तमेन इति विशेष्यस्य च श्लेषेण प्रस्तुतस्य विष्णुतुल्यस्य सत्पुरुषस्याक्षेप इति श्लेषहेतुका अप्रस्तुतप्रशंसालङ्कारः। समासोक्तिहेतुका येनास्यभ्युदितेन चन्द्रगमितः क्लान्तिं रवौ तत्र ते युज्येत प्रतिकर्तुमेव न पुनस्तस्यैव पादग्रहः क्षीणे नैतदनुष्ठितं यदि ततः किं लज्जसे नो मनात् अस्त्येवं जडधामता तु भवतो यद् व्योम्नि विस्फूर्जसे। अत्र कश्चिन्निर्धनः सततमेव जीविकार्थं कमपि धनिकं तत्पादग्रहणपूर्वकं तिरस्कृतोऽपि अनुसरति एव किन्तु अन्येषां पुरतः आत्मनः श्लाघामेव प्रकटयति। तदेव सूर्यचन्द्रमसोः वृत्तान्तेनोपस्थाप्यते अत्र। सूर्यचन्द्रमसोः वृत्तं तु अप्रस्तुतं निर्धनधनिकयोः वृत्तान्तमेव प्रस्तुतम् इति वर्णितेन अप्रस्तुतेन प्रस्तुत आक्षिप्यते। अत एवात्र अप्रस्तुतप्रशंसा अलङ्कारः। समासोक्तेः एतदेव साधर्म्यं यत् विशेष्यभूतौ सूर्याचन्द्रमसौ नैव श्लिष्टौ। विशेषणपदान्यानि तु द्वयर्थकानि। अत एव समासोक्तिमूला प्रस्तुतप्रशंसा इति अत्र। सादृश्यहेतुका इदानीम् आदाय वारिपरितः सरितां मुखेभ्यः किं तावदर्जितमनेन दुरर्णवेन क्षारीकृतं च वडवादहने हुतं च पातालकुक्षिकुहरे विनिवेशितं च। अत्र पद्ये सर्वेभ्यः धनम् आकृष्य असद्व्ययं कुर्वाणः कश्चित् धनिकः प्रस्तुतः। अप्रस्तुतश्चास्ति समुद्रः। अत्र श्लेषः नास्ति किन्तु सादृश्यमर्यादयैव अप्रस्तुतरूपसमुद्रवर्णनेन प्रस्तुतरूपस्य धनिकस्य प्रतीतिर्जायते केवलं सादृश्यबलात् इति। सादृश्यहेतुका प्रस्तुतप्रशंसा अत्र ज्ञेया। क्षारीकृतम् इत्यस्यार्थः अनुचितेषु कार्येषु धननाशः। बडवाग्नौ दहनस्याभिप्रायः व्यर्थतया धनविनाशः। पातालकुक्षौ विनिवेशनस्य भावोऽस्ति व्यर्थतयैव सञ्चयः अनुपयोगश्चेति। तुल्यप्रस्तुते तुल्याभिधानरूप अप्रस्तुतप्रशंसा त्रिविधा इति निरूप्यते पुनः ग्रन्थकारः। त्रैविध्यमेव भवति। त्रैविध्यम् एवं भवति क्वचिद् वाच्यार्थे प्रतीयमानार्थानध्यारोपमात्रेण क्वचित् प्रतीयमानार्थाध्यारोपेण क्वचित् चांशभेदेन तदध्यारोपानारोपाभ्यां क्वचिद् वाच्यार्थे प्रतीयमानार्थ अनध्यारोपेण यथा अब्धेरम्भः स्थगितभुवना भोगपातालकुक्षेरित्यादि पद्यं वर्तते। अत्र प्रतीयमानो व्यङ्ग्यः आरोपं विनैवार्थलाभः अध्यारोपेण यथा कस्त्वं भोः कथयामि दैवहतकं मां विद्धि शाकोटकं वैराग्यादिव वक्षि साधुविदितं कस्मादिदं कथ्यते। वामेनात्र बटस्तमध्वगजनः सर्वात्मना सेवते नच्छायापि परोपकारकरणे मार्गस्थितस्यापि मे। अत्र पद्ये सत्पात्रेण स्वदत्तस्य धनादिकस्य कृतस्योपकारस्य वा अस्वीकारात् खिन्नः
अधम जाति दानशील कश्चि पुरुष प्रस्तुत शाखोटकस्तावत् अप्रस्तुत शाखोटकस्तावत् श्मशान वृक्ष श्मशानोत्पत्तित्वात् न तथाश्रय योग्य यथा अन्यत्रस्थाः वृक्षाः। अत्र अचेतनेन वाच्यार्थेन शाखोटकेन उक्ति प्रत्युक्त्य संभवात् वाक्यार्थे शाखोटकादि रूपे प्रतीयमानार्थस्य अधमजातेः दानशीलस्य प्रभृतेरारोप अपेक्षितः इत्यनेनाध्यारोपवशात् अत्र अप्रसृत प्रशंसा इति। क्वचित् अंशेषु अध्यारोपेण यथा सो पूर्वो रसना विपर्ययेत् इत्यादि पद्यं वर्तते। अत्र उदाहृते पद्ये अप्रस्तुतयोर् गजद्विरेफयोरभिधानेन तुल्ययोः प्रस्तुतयोः सेव्यसेवकयोर् निर्वारकानुमतयोः पुरुषयोः श्लेषमुखेनाक्षेप इति अप्रस्तुत प्रशंसा। कर्णचापलांशे वाच्ययोः गजभ्रमरयोः सेव्यसेवक पुरुषरूप प्रतीयमानाद्यर्थानध्यारोपेण अन्यत्र तु रसना विपर्ययादि रूपांशत्रये तयोस्तदध्यारोपेणैव भवति। अतएवात्र प्रतीयमान पुरुषस्य अनध्यारोपः हेतुरिति भ्रमरस्यासेवने हेतुरेव इत्याशयः इत्यलम्। इदानीम् अतिशयोक्तिः तत्र लक्षणं वर्तते। निगीर्याध्यवसानं तु प्रकृतस्य परेण यत् प्रस्तुतस्य यदन्यत्वं यद्यर्थोक्तौ च कल्पनं कार्यकारणयोर्यश्च पौर्वापर्यविपर्ययः विज्ञेयातिशयोक्तिः सा। अत्र अतिशयोक्तेः किमपि सामान्यं लक्षणं नास्ति यतोहि अतिशयोक्तिरिति अन्वर्थसंज्ञा इत्यस्याशयोस्ति अतिशयः अतिशयिता प्रसिद्धिम् अतिक्रान्ता लोकातीता उक्तिः अतिशयोक्तिरिति। वस्तुतः अयं योगरूढशब्दः यः केवलम् अत्र वर्णितानां चतुर्णां कृते प्रयुज्यते नैव सर्वेषां लोकातिक्रान्तवस्तूनां कृते इति स्मरणीयं भवति। इत्थम् अतिशयोक्तिरियं चतुर्धा यथा प्रथमा अतिशयोक्तिः परेण उपमानेन निगीर्य कवलीकृत्य पृथगनिर्दिश्य यत् प्रकृतस्य उपमेयस्य अध्यवसानम् आहार्याभेदनिश्चयः तत् प्रथमा इयमेव रूपकातिशयोक्तिरिति कथ्यते। यत् प्रस्तुतस्य बुद्धिसन्निहितस्य अन्यत्वमन्यप्रकारेण वर्णनं तद्वितीया भेदकातिशयोक्तिः इति। यच्च यद्यर्थस्य यदि शब्देन चेत् शब्देन वा यदि शब्दार्थस्योक्तौ सत्यां कल्पनम् असंभविनोस्य कल्पनम् सा तृतीया सम्बन्धातिशयोक्तिः। यश्च कार्यकारणयोः पौर्वापर्यस्य कारणान्तरं कार्यम् इति प्रसिद्धस्य पूर्वपरभावस्य विपर्ययो वैपरीत्यं सा चतुर्थी कार्यकारणपौर्वापर्यविपर्ययातिशयोक्तिः। इदानीं रूपकातिशयोक्तिः यथा कमलमनम्भसि कमले कुवलये च तानि कनकलतिकायां सा च सुकुमारसुभगेत्युत्पातपरम्परा केयम् इत्यत्र मुखादिरूपमेयानां निगरणम् उपमानेन तेन मुखादि कमलादिरूपतया ध्यवसितम् इति। भेदकातिशयोक्तिः अन्यत् सौकुमार्यम् अन्येव च कापि वर्तनच्छाया श्यामा सामान्यप्रजापतेः रेखैव च न भवति इत्यत्र अन्यदेव सौकुमार्यम् इत्युक्त्यास्याः सौन्दर्ये सौन्दर्यान्तरात् अतिशयः प्रतीयते इति अन्यत्ववर्णनरूपाभेदे भेदाध्यवसायात्मिकातिशयोक्तिः। सम्बन्धातिशयोक्तिः राकायाम् अकलङ्कं चेत् अमृतांशोर्भवेद् वपुः तस्या मुखं तदा साम्य पराभवमवाप्नुयात्। असंभविनोऽर्थ यत्कल्पनं यदि शब्देन चेत् शब्देन वा क्रियते तत्रोक्तौ सम्बन्धातिशयोक्तिः। अत्र उदाहरणे चन्द्रेण सह मुखस्य साम्यं कल्पितमेव न तु वास्तविकं चेत् चन्द्रमसः मण्डलम् अकलङ्कं तदा नायिकामुखं चन्द्रसादृश्यमेव तिरस्कारः इति अवाप्नुयात्।
इत्यनेन मुखस्य अतिशयः प्रतीयते इति अतिशयोक्तिः। कार्यकारणयोः विपर्यय रूपातिशयोक्तिः। कारणस्य शीघ्रकारितां वक्तुं कार्यस्य पूर्वमुक्तौ सति इयं चतुर्थी अतिशयोक्तिः। अर्थात् झटिति कार्यकारित्वं बोधयितुं कार्योत्पत्त्युपयुक्त कालात् पूर्वं कथने जाते इयं जायते। विपर्ययश्च द्विविधः, कार्यस्य प्राथम्येन सहभावेन च। अत्र केवलम् आद्यमेव उदाहृतं, यथा हृदयमधिष्ठितमादौ मालत्याः कुसुमचापबाणेन चरमं रमणी वल्लभ लोचनविषयं त्वया भजत। मध्येऽस्मिन् कारणस्य रमणी वल्लभाधिष्ठानस्य शीघ्रकारितां वक्तुं कार्यस्य कन्दर्पाधिष्ठानस्य प्रथममुक्तिरिति कार्यकारणयोः पौर्वापर्यविपर्यता इत्यनेन अत्र एवं भूतातिशयोक्तिः इति। अतः परं प्रतिवस्तुपमा अलङ्कारः निरूप्यते। तत्र लक्षणं वर्तते, प्रतिवस्तुपमा तु सा सामान्यस्य द्विरेकस्य यत्र वाक्यद्वये स्थितिः। अस्य अलङ्कारस्य वृत्तिः वर्तते, साधारणो धर्मः उपमेयवाक्ये उपमानवाक्ये च कथितपदस्य दुष्टतया अभिहितत्वात् यदुपादीयते सा वस्तुना वाक्यार्थस्योपमानत्वात् प्रतिवस्तुपमा इति वर्तते वृत्तिः। प्रतिवस्तु प्रतिवाक्यार्थम् उपमा साधारणधर्मः अस्याम् इति प्रतिवस्तुपमा। अत्रायम् आशयः यत् एकस्य सामान्यस्य साधारणधर्मस्य वाक्यद्वये उपमानोपमेययोः यस्याम् अलङ्कृतौ द्विर्द्विवारम् उपादानम्, अर्थात् शब्दभेदेन कथितस्य पदस्य दुष्टत्वात् सा प्रतिवस्तुपमा। उदाहरणं यथा, देवीभावं गमिता परिवारपदं कथं भजतु एषा, न खलु परिभोगयोग्यं दैवतरूपाङ्कितं रत्नम् इति। अत्र पद्ये कथं भजतु इत्यनेन परिवारपदभजनस्य अनौचित्यं प्रत्यायते। न खलु इत्यनेन च परिभोगस्य इति एकस्यैव अनौचित्यरूपसामान्यस्य शब्दभेदेन द्विवारम् उपादानम्। अत्र पूर्ववाक्यम् उपमेयभूतम्, उत्तरवाक्यञ्च उपमानभूतम्। इत्थं दैवतरूपाङ्कितस्य रत्नस्य भोगयोग्यत्वं यथानुचितं तथा देव्याः परिवारपदयोग्यत्वम् अनुचितम् इति औपम्यपर्यवसानम् इत्यनेनात्र प्रतिवस्तुपमा। मालारूपा प्रतिवस्तुपमा अपि प्रदर्शितात्र ग्रन्थे वाग्देवतावतारेण। उदाहरणं यथा, यदि दहत्यनलोऽत्र किमद्भुतं, यदि च गौरवमद्रिषु किन्ततः, लवणमम्बु सदैव महोददेहे प्रकृतिरेव सताम् अविषादित। अत्र पद्ये किमद्भुतं किन्ततः सदैव प्रकृतिः एव इति विभिन्नैः शब्दैः अद्भुतभावरूपस्य एकस्य सामान्यधर्मस्य सर्वत्र वाक्यचतुष्टये इति। अतः उपादानम् इत्यनेन अत्र माला प्रतिवस्तुपमा। अतः परम् एवम् अन्यत्राप्यनुसर्तव्यम् इति लिखितं ग्रन्थे। अत्र अन्यत्रस्य वैधर्म्यस्थलेपि इत्यर्थः स्वीकरणीयः। अतः परं दृष्टान्तालङ्कारः, दृष्टान्तः पुनरेतेषां सर्वेषां प्रतिबिम्बनम् इति तु वर्तते लक्षणम्। वृत्तिः वर्तते, एतेषां साधारणधर्मादीनां दृष्टः अन्तः निश्चयः यत्र स दृष्टान्तः इति। अत्रेदं बोध्यं यत् वाक्यद्वये अर्थात् उपमेयवाक्ये उपमानवाक्ये च उपमानोपमेयसाधारणधर्माणां सर्वेषां बिम्बप्रतिबिम्बभावः न तु एकत्वं, तत्रायं दृष्टान्तालङ्कारः। पूर्वतः वाक्यद्वयस्यात्र अनुवर्तनं, द्वयोः अर्थयोः द्विरूपादानं बिम्बप्रतिबिम्बभावः। इत्थम् एवं वक्तुं शक्यते, बिम्बप्रतिबिम्बभावापन्नसाधारणधर्मादिकं वाक्यार्थयोः आर्थम् औपम्यं दृष्टान्तालङ्कारः।
एकस्यार्थस्य शब्दद्वयेनाभिधानं चेत् तत्र वस्तु प्रतिवस्तु भावः न तत्र दृष्टान्तस्य संभावना। एवं प्रकारेण अस्य दृष्टान्तस्य साधर्म्य वैधर्म्याभ्यां द्वैविध्यं दृश्यते। अत्र उदाहरणं साधर्म्यस्य यथा त्वयि दृष्ट एव तस्या निर्वातिमनो मनोभवज्वलितं आलोके हिमांसुर्विकसति कुसुमं कुमुद्वत्याः। अत्र नायिका सखी नायकं प्रति नायिका विषये निरूपयति यत् तस्याः मनः त्वां विलोक्य सद्य एव श्रमम् उपयाति। एतत्तु समीचीनमेव यत् चन्द्रमसः प्रकाशे एव कुमुदिनीपुष्पं विकसति। अत्र पद्ये नायकचन्द्रयोः नायिका कुमुद्वत्योः मनः कुसुमयोः मनोभवज्ज्वलितसूर्यकिरणज्ज्वलितयोः निर्वाणप्रकाशयोश्च बिम्बप्रतिबिम्बभावः इत्यनेन अत्र दृष्टान्तालङ्कारः साधर्म्येण वैधर्म्येण उदाह्रियते। तवा हवे साहसकर्मशर्मणः करं कृपाणान्तिकमानिनी शतः भटाः परेषां विसरारुता मगुः दधत्यवाते स्थिरतां हि पांसवः। केनापि कविना कश्चित् राजा अत्र स्तूयते यत् युद्धे साहसकर्मण्येव सुखं मन्यमानस्य ते करं खड्गसमीपम् आनेतुम् इच्छतः शत्रवः पलायमानाः सञ्जाताः। दृष्टान्तोत्र दीयते रजांसि धूलिकणाः अनिलाभावे एव स्थिरतां दधति इति। इत्यत्र तु वाते पांसवः स्थिरतां न दधति इत्येवं रूपे वैधर्म्य विपर्यये साधर्म्य पर्यवसानम् इति। अत्र पांशुभटयोः पलायनस्थिरत्वयोर्बिम्बप्रतिबिम्बभावः इत्यनेन अत्र दृष्टान्तालङ्कारः। दीपकं दीपकालङ्कारः इदानीं प्रस्तूयते। तस्य लक्षणं वर्तते सकृद्वृत्तिस्तु धर्मस्य प्रकृता प्रकृतात्मनां सैव क्रियासु बह्वीषु कारकस्येति दीपकम्। वृत्तिः वर्तते प्राकरणिका प्राकरणिकानाम् अर्थात् उपमानोपमेयानां धर्मः क्रियादिः एकवारमेव यदुपादीयते तत् एकस्थस्यैव समस्तवाक्यदीपनात् दीपकम् इति। अत्रेदं तात्पर्यं यत् प्राकरणिकम् उपमेयम् अप्राकरणिकम् उपमानं तद्रूपाणां धर्मिणां धर्मस्य क्रियादिरूपस्य एकवारमेवोपादानं यत् तत् एकं दीपकम्। बह्वीषु क्रियासु सतीषु कारकस्य कर्त्रादिकारकमध्ये कस्यापेकस्य सैव सकृद्वृत्तिः द्वितीयं दीपकम् इति। क्रियादिदीपकं कारकदीपकं चेति द्विविधं दीपकम्। एवमपि वक्तुं शक्यते यत् एकस्य धर्मस्य एकवारं प्रस्तुताप्रस्तुतो भयवृत्तित्वे आद्यम् एकस्य कारकस्य एकवारमेव अनेकासु क्रियासु सम्बन्धे सति द्वितीयम् इति। यथाक्रमम् उदाह्रियते प्रथमं यथा कृपणानां धनं नागानां फणमणिः केसराः सिंहानां कुलबालिकानां स्तनाः कुतः स्पृश्यन्ते अवृतानाम्। अत्र पद्ये वर्णनीयत्वेन प्रस्तुतानां कुलवधुस्तनानां तदुपमानत्वेन अप्रस्तुतानां कृपणधनादीनां च स्पर्शक्रियारूपसाधारणधर्मस्य सकृत् उपादानम् इति क्रियादीपकं। कारकदीपकं यथा स्विद्यति कूणति वेल्लति विचलति निमिषति विलोकयति तिर्यक् अन्तर्नन्दति चुम्बितुमिच्छति नवपरिणयावधूः शयने। अत्र अनेकासु क्रियासु एकस्य वधुरिति कर्तृकारकस्य शयने इत्यधिकरणस्य कारकस्य वा सकृतुपादानात् कारकदीपकम्। मालादीपकं यथा मालादीपकम् आद्यं चेद् यथोत्तरगुणावहन्। अत्रेदं तात्पर्यं यत् यत्र आद्यं पूर्वं पूर्वं वस्तु यथोत्तरम् उत्तरमुत्तरं वस्तु प्रति गुणावहः उपकारकं चेत् तदा मालादीपकम् इत्याख्योऽलङ्कारः। उदाहरणं यथा सङ्ग्रामाङ्गणमागतेन भवता चापे समारोपिते देवा कर्णय येन येन सहसा यद्यत् समासादितं कोदण्डेन शराः शरैः अदिशि तेनापि भूमण्डलं तेन त्वं भवता च कीर्तिरतुला कीर्त्या च लोकत्रयम्। अर्थस्तु स्पष्टतैव प्रतिभाति यथा मालायां पूर्वपूर्वग्रथितपुष्पाणाम् उत्तरोत्तरधारणात् उपकारकत्वं तथा अत्रापि मालारूपता इत्यनेन अत्र मालादीपकम्।
तुल्य योगिता नियतानां सकृत धर्मः सापुनस्तुल्य योगिता इति नियतानां प्राकरणिकानामेव अप्राकरणिकानामेव वा इति अत्रेदं बोध्यं यत् नियतानां वर्णनीयत्वेन प्रकृतानां प्रस्तुतानामेव अन्योपमानत्वेन अप्रस्तुतानामेव वा अर्थात् उभयोर्मध्ये एकस्य एकस्याप्येकस्यैव इति साधारण धर्मः गुणक्रियान्यतर रूपः एकबारमेव यदुपादियते सा धर्मस्यैकबारमेवोपादान रूपा तुल्य योगिता शब्दार्थयोरुपकारकत्वात् अलंकरण विधानात् इत्याशयः अस्यालंकारत्वं तुल्ययोगः शब्दस्यार्थः एकस्मिन्नेव धर्मेऽन्वयः इयमेव स्थितिः दीपकेऽपि किन्तु तत्र प्रकृता प्रकृतयोरुभयोरेव साधारण धर्मस्य सकृतुपादानं भवति तुल्ययोगितायां तु केवलं प्रकृतानाम् अप्रकृतानां वा अतएव तुल्यश्चासौ योगः तुल्ययोगः एकधर्मान्वयः सोऽस्ति येषां ते तुल्ययोगिनः तेषां भावः तुल्ययोगिता इति इदानीम् उदाह्रियते तत्र प्रथमः प्रकारः पाण्डुक्षामं वदनं हृदयं सरसं तवालसं च वपुः आवेदयति नितान्तं क्षेत्रीयरोगं सखि हृदन्तः अत्र पद्ये विरहानुभावत्वेन प्रकृतानामेव पाण्डुतादीनां धर्मतया आवेदनक्रियारूपः साधारणधर्मः एकबारमेवोपात्तः इति अनेन तुल्ययोगिता द्वितीयप्रकारमुदाहरति कुमुदकमलनीलनीरजालिर्ललितविलासजुषोः दृशोः पुरः का अमृतमृतरश्मिरम्बुजन्म प्रतिहतमेकपदे तवाननस्य नायिका सौन्दर्यबलात् पराभूतः कश्चिन्नायकः तां प्रशंसामुखेन वदति यत्ते नेत्रयोः ललितविलासः विलसति अनयोः नेत्रयोः समक्षं कुमुदकमलनीलोत्पलस्य राशेरपि तुलना नैव ते मुखादपि अमृतं चन्द्रमा अम्बुजम् इत्येते एकेनैव वारेण निर्जिताः पद्येऽस्मिन् पूर्वार्धे नायिकानयनयोपमानत्वेन अप्रस्तुतानां कुमुदादीनां धर्मतया का इति पदव्यङ्ग्योऽधिक्षेप उपात्तः उत्तरार्धेन आननोपमानत्वेन प्रस्तुतानामेवामृतादीनां धर्मतया प्रतिहतत्वम् इति च एको धर्म उपात्तः इति तुल्ययोगित्वम् अत्राशङ्क्यते यत् कथं नात्रोपमया निर्वाहः तर्हि एवं बोद्धव्यं यत् अधिक्षिप्तत्वेन कुमुदादीनां प्रतिहतत्वेन च अमृतादीनां मिथः सादृश्यप्रतीतावपि तावन्मात्रकृतः न चमत्कारः अपि तु एकधर्मान्वयकृते एव अतोऽत्र तुल्ययोगिता अतः परं व्यतिरेकः लक्षणं वर्तते उपमानाद्यदन्यस्य व्यतिरेकः स एव सः वृत्तौ वर्तते अन्यस्य उपमेयस्य व्यतिरेक आधिक्यम् इति अत्रायमाशयः यत्र काव्ये उपमानात् उपमानापेक्षया अन्यस्य अर्थात् उपमेयस्य यो व्यतिरेकः अर्थात् गुणविशेषकृतोत्कर्षः तत्र एवं भूतः व्यतिरेक एव व्यतिरेकालङ्कारनाम्ना निरूप्यते अत्र व्यतिरेकस्य अस्य चतुर्विंशतिभेदाः कथिताः ग्रन्थकारेण किन्तु तत्पूर्वमलङ्कारसर्वस्वे रुय्यकाचार्येण यदुदाहृतं तन्न सहते अतः प्रथमं तद्दूषयति यथा क्षीणक्षीणोऽपि शशी भूयो भूयोऽभिवर्तते सत्यं विरमप्रसीदसुन्दरी यौवनम् अनिवर्ति यातं तु इति रुय्यकेनात्र व्यतिरेकः इत्थं प्रदर्शितः उपमानभूतस्य शशिनः क्षीणतायामपि पुनर्वृद्धि इति उत्कर्षः उपमेयभूतस्य यौवनस्य तु न पुनरावर्तनम् इत्यपकर्षः इत्थम् अत्र उपमेयापेक्षया उपमानस्योत्कर्षः इति व्यतिरेकालङ्कारः एवं प्रकारेण रुय्यकमते उपमानात् उपमेयस्य न्यूनतायामपि व्यतिरेकालङ्कारः किन्तु एतत् समीचीनं नास्ति यत् उपमानापेक्षया उपमेयस्य न्यूनता तु भवत्येव तर्हि किमत्र वैशिष्ट्यं वैशिष्ट्यं तु उपमानापेक्षया उपमेयस्य यदाधिक्यं स्यात् तदा भवति अतः अत्र मम्मटाचार्येण लिखितं क्षीणक्षीणोऽपि इत्यादि पद्ये उपमानस्य उपमेयादाधिक्यमिति केनचिदुक्तं तद् अयुक्तम् अत्र यौवनगतास्थैर्याधिक्यं हि विवक्षितम् इति अतः परम् अस्य व्यतिरेकस्य भेदान् निरूपयति यथा
हेत्व रुक्तावनुक्तानां त्रये साम्ये निवेदिते शब्दार्थाभ्याम अथाक्षिप्ते श्लिष्टे तद्वत् त्रिरष्ट तत् व्यतिरेकस्य हेतुः उपमेयगतमुत्कर्ष निमित्तम् उपमानगतमपकर्ष कारणं तयोर्द्वयोरुक्तिः एकतरस्य द्वयोर्वा अनुक्तिरित्य मुक्तित्रयम् एतद्भेदचतुष्टयम् उपमानोपमेयभावे शब्देन प्रतिपादिते आर्थेन च क्रमेणोक्ताः चत्वार एव भेदाः आक्षिप्ते चौपम्ये तावन्तैव एवं द्वादश एते श्लेषेपि भवन्ति इति चतुर्विंशति भेदाः इति इदानीम् आक्षेपः निषेधो वक्तुमिष्टस्य यो विशेषाभिदित्सया वक्ष्यमाणोक्तविषयः स आक्षेपो द्विधा मतः वृत्तिः वर्तते विवक्षितस्य प्राकरणिकत्वादनुपसर्जनीयकार्यस्य अशक्यवक्तव्यत्वम् अतिप्रसिद्धत्वं वा विशेषं वक्तुं निषेधो निषेध इव यः सः वक्ष्यमाणविषये उक्तविषयश्चेति द्विधा आक्षेप इति अत्रेदं बुद्धिं यत् वक्तुमिष्टस्य प्राकरणिकत्वात् वचनार्हस्य अवचनार्हस्य वा यो निषेधः अभिधाननिषेधः सः आक्षेपः निषेधो निषेध इवेत्यर्थः शब्दगत्या निषेधेऽपि अर्थगत्या विधेरेव प्रतिपत्तेः किं तावदेतस्य प्रयोजनमित्याकाङ्क्षायामाह लक्षणे विशेषाभिदित्सया अर्थात् वक्ष्यमाणविषये अशक्य वक्तव्यत्वम् उक्तविषये अतिप्रसिद्धत्वं चेति विशेषः तस्य अभिदित्सया प्रतिपादनेच्छया इत्यर्थः इत्थम् अयम् आक्षेपः द्विधा भवति वक्ष्यमाणविषयः उक्तविषयश्चेति वक्ष्यमाणविषयनिषेधरूप आक्षेप यथा एहि किमपि कस्या अपि कृते निष्कृपभणामि अलम् अथवा अविचारितकार्यारम्भकारिणीं म्रियतां न भणिष्यामि इति इत्यत्र काञ्चित् नायकं प्रति नायिका सखी भणति पद्येऽस्मिन् विरहजनितः नायिकासन्तापातिशयः अवश्यमेव वक्तुम् इष्टः वक्ष्यमाणः निषिद्धः अर्थात् न चासौ सख्या विरहातिशयः विशिष्य वक्तुं शक्य इति द्योतयितुं निषिद्ध इति आक्षेपालङ्कारः अस्य द्वितीयमपि उदाहरणं वर्तते तत् स्वयमेव ऊह्यम् इदानीं विभावना क्रियायाः प्रतिषेधेऽपि फलव्यक्तिर्विभावना अस्य उदाहरणं वर्तते कुसुमलताभिरहताप्यधत्तरुजमालिकुलैरदष्टापि परिवर्तते स्म नलिनीलहरीभिरलोलिताप्यघूर्णत सा अत्र लताहननं पीडाहेतुः भ्रमरदंशः परिवर्तनहेतुः तरङ्गसम्बन्धः घूर्णनहेतुश्च तेषाम् अभावेऽपि तत्कार्यस्य पीडादिरूपस्यात्र प्रकाशनं विभावना इति विरहातिशयरूपस्य अप्रसिद्धस्य कारणस्य विभावनात् अतः परं विशेषोक्तिः विशेषोक्तिरखण्डेषु कारणेषु फलावच इति वर्तते लक्षणम् अत्रायम् आशयः यत् कथितेष्वपि प्रसिद्धकारणेषु कार्याभाववचनं यत्र तत्रायं विशेषोक्तिरलङ्कारः अस्याः विशेषोक्तेः त्रैविध्यं दर्शितं ग्रन्थे तत्र अनुक्तनिमित्ता उक्तनिमित्ता अचिन्त्यनिमित्ता च अत्र एकमेव उदाहरणं दीयते अनुक्तनिमित्तायाः यथा निद्रानिवृत्ता उदिते द्विरत्ने सखी जने द्वारपदं प्राप्ते श्लथीकृता श्लेसरसे भुजङ्गे चचाल नालिङ्गनतुङ्गनासा इत्यत्र निमित्तस्य अनुरागातिशयस्य अनुक्तेः अनुक्तनिमित्ता अतः परं यथासङ्ख्यम् अलङ्कारः लक्षणं वर्तते यथासङ्ख्यं क्रमेणैव क्रमिकाणां समन्वयः अत्रेदं तात्पर्यं यत् क्रमिकाणाम् अर्थात् क्रमवतां पदार्थानाम् उपदेशक्रमेणैव समन्वयः सम्बन्धो यत्र तत्र यथासङ्ख्यम् इत्याख्यः अलङ्कारः अत्र उदाहरणं वर्तते एकस्त्रिधा वससि चेतसि चित्रमत्र देवद्विषां च विदुषां च मृगीदृशां च तापं च सम्मदरसं च रतिं च पुष्णन् सौर्योष्मणा च विनयेन च लीलया च अत्र पद्ये कश्चित् राजा स्वसौर्यतापेन शत्रूणां हृदये सन्तापं नम्रतया विदुषां समवाये आनन्दं सुन्दरीणां च मनसि स्वविलासेन मनसिजं जनयति इत्यत्र क्रमनिर्वाहात् यथासङ्ख्यम् इति तर्हि एवं प्रकारेण अत्र मया आप्रस्तुतप्रशंसा अतिशयोक्ति विभावनाविशेषोक्ति प्रभृतीनाम् अलङ्काराणां निरूपणं कृतम् एते तावत् अलङ्काराः शनैः शनैः विकसिताः सञ्जाताः उक्तिवैचित्र्यं स्वीकृत्य इति अस्माभिः वक्तुं शक्यते येष्वपि अलङ्कारेषु भरतमुनिना
लक्षणानां यन् निरूपणं कृतं ततोपि किञ्चित् तत्त्वं स्वीकृत्य एषु अलङ्कारेषु आचार्यैः कापि नवीना योजना कृता, अतः एतेषाम् अलङ्काराणां विकासः सञ्जातः। धन्यवादाः।